स्वरूपे विशालाति विद्यन्ते नमस्ते पुण्डरीकं स्थितिरीते पुण्डरीकं करेशुभे पुण्डरीकं विशालाति विद्यन्ते नमो नमः। ओम नमो नमः श्री गुरुवे नमः। मम नाम देवैत्यपतिः। मम कक्ष आचार्य पद्मावर्ष। मम विभागः पुराण इतिहासः। अहं केन्द्रीय संस्कृत विश्वविद्यालय श्री सदाशिव परिसरे अध्ययनं पठामि। अद्यः अहं श्रीमद्भागवत महापुराणस्य दशमस्कन्धः अष्टमोऽध्यायः विषये किञ्चित् वदामि। अहं विषय श्रीकृष्ण बाल्यलीला महोत्सव। 3 श्रीमद्भागवतः परिसरः भगवान् व्यासदेवः सम्प्रदायः महापुराणः महाभारतस्य योगसूत्रः ब्रह्मसूत्रस्य विजयः यदा तस्य महर्षिः यदा सन्ति तदा महर्षिर्नास्त्येव महापुराणस्य उपदेशनः भविनः भावः विसर्गः परमः सन्तिः प्राप्तवनः। श्रीमद्भागवतः महाभारत श्रीकृष्णाय साङ्ख्यतः सप्तमय श्रीब्रह्मः स्थापकः विनिष्टः अविलक्ष्यः एव कृतः अपि सः गर्वपूर्वकः वदति प्रत्यतुः अस्मानः च कृतः स्वतः गृहस्य स्वामी भवति न केवलः नित्यनः अस्माकं निर्मलश्च सः सूत्रमुत्रादिकः अपि जनयति यदि भवन्ति किञ्चित् परयन्ति तैः तत्र सः स्थिरः अन्यः कः विद्यमानः उपयोगः करोति अत्र सः शिलाः प्राप्तिमः इव दृश्यते वयः निषेधः सः मुनिः गोपीः एवं वन्दितः श्रीकृष्णस्य विश्वमन्यत्रयेन सम्मुखं कमलः पश्यन्ते आश्वनः तस्य स्थितिः दृष्टावः नन्दनहरोपिणी यस्यन्दाजिः तस्य हरतिः समतस्य प्रेमस्य आनन्दस्य जलपावनः भवति स्म सा तादृशतः आरब्धा यतः सा स्वस्य कृते स्वस्य अपि न समः ताडयस्य विषय अपि चिन्तयतु न समः। एकदा बलरामः इत्याद्यः गोपाः श्रीकृष्णः स्वयः तो मातः यस्यादामः अग्रयत्रः अवदनः मातुं कयोः शुभश्चित्तङ्क यः सदा श्रीकृष्णस्य यस्य यचित्तः धारयति समः तस्य नः श्रीकृष्णस्य तीर्णानि भयानः समः ताडयन्ति उवाच किमर्थः तो दृष्टः तो अतीवः अनादरः पुनः विवः एकान्तः निगृणः किमर्थः परन्तु भवतः नळस्य मित्राणि किं वदन्ति भवतः अग्रजः अपि तस्य पक्षतः साङ्ख्यः तदानीं भागवतः श्रीकृष्णाय नः कयः मां वयं मुक्तिकाः नः ते सर्वे मुसः वदन्ति सन्ति यदि भव्यन्ते एतानि सत्यः तैः मम सम्मुखे भवन्तः पुरतः एव असिद्ध भवन्ते दृष्टः जस्वः दाज्यः वाचः साधुः यदि एवं त्रयैः मुख्य मातः भागवतः श्रीकृष्णमुखे परीक्षितः श्रीकृष्णस्य अन्यतमः अस्ति केवलः विनयदास्य नः
दस्युः धार्जिः तस्यः मुखस्य समस्तः जगतः स्थितः दृष्टवान् आकाशः सदृशं पर्वतः परदूरं सः समग्रः पृथिवी प्रवाहितः वायुः विद्युतः अग्निः चन्द्रश्च तारा जलः प्रकाशः वायुर्यनः देवानन्दः अपश्च तत्र गुणश्च श्रीकृष्णस्य मुखे ओङ्कारस्य कृतः दृष्टः सर्वे धन्यवादः।